प्राच्यां रक्षतु मे तारा कामरूपनिवासिनी आग्नेयां षोडशी पातु याम्यां धूमावती स्वयं नैऋत्यां भैरवी पातु वारुण्यां भुवनेश्वरी वायव्यां सततं पातु छिन्नमस्ता महेश्वरी कौबेर्यां पातु मे देवी श्रीविद्या बगलामुखी ईशान्यां पातु मे नित्यं महात्रिपुरसुन्दरी ऊर्ध्वरक्षतु मे विद्या मातङ्गी पीठवासिनी सर्वतः पातु मे नित्यं कामाख्या कलिका स्वयं ब्रह्मरूपा महाविद्या सर्वविद्यामयि स्वयं शीर्षे रक्षतु मे दुर्गा भालं श्रीभवगेहिनी त्रिपुराभ्रूरयुगे पातु शर्वाणी पातु नासिकां चक्षुषी चण्डिका पातु श्रोत्रे नीले सरस्वती। मुखं सौम्यमुखी पातु ग्रीवां रक्षतु पार्वती जिह्वां रक्षतु मे देवि जिह्वाल्लनभीषणा वाग्देवी वदनं पातु वक्षः पातु महेश्वरी बाहु महाभुजा पातु कराङ्गुलीः सुरेश्वरी पृष्ठतः पातु भीमास्या कट्यां देवी दिगम्बरी उदरं पातु मे नित्यं महाविद्या महोदरी उग्रतारा महादेवी जङ्घोरु परिरक्षतु गुदं मुष्कं च मेदं च नाभिं च सुरसुन्दरी पादाङ्गुलिः सदा पातु भवानी त्रिदशेश्वरी रक्तमासास्ति मज्जादीन पातु देवी शवासना महाभयेषु घोरेषु महाभयनिवारिणी पातु देवी महामाया कामाख्या पीठवासिनी दिव्य सिंहासनकृताश्रया पातु श्रीकालिकादेवी सर्वोत्पादेषु सर्वदा रक्षाहीनं तु यत्स्थानं कवचेनामपि वर्जितं तत्सर्वं सर्वदा पातु सर्वरक्षणकारिणि इदं तु परमं गुह्यं कवचं मुनिसत्तं भयोक्तं ते सर्वरक्षाकरं परम् अनेन कृत्वा रक्षान्तु निर्भयः साधको भवेत् न घूरं। स्पृशेद्भयम् घोरम् मन्त्रसिद्धिविरोधकम् जायते च मनःसिद्धिर्निर्विघ्नेन महामते इदं यो धारयेत् कण्ठे बाहौ वा कवचम् महत् अव्याहताज्ञः स भवेत् सर्वविद्याविशारदः सर्वत्र लभते सौख्यम् मङ्गलम् तु दिने दिने यः पठेत् प्रयतो भूत्वा कवचं चेदमद्भुतं स देव्याः पदवीं याति सत्यं सत्यं न संशयः